यतां तस्मै षष्ठगो होत प्रत्यशृणात् स षड्ढोतो भवत् षड्ढोतो हवै न मैषः तं वा एतगं षड्ढोतगं सन्तम् षड्ढोते त्याजक्षते परोक्षेण परोक्ष प्रिया इव हि देवाः आत्मन्नात्मन्नित्यमन्त्रयत तस्मै पञ्चमगो होत प्रत्यशृणोत् पञ्चहूतो भवत् पञ्चहूतो हवैन मैषः तं वा एतं पञ्चहूतगुं सन्तम् पञ्चहूते त्याजक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यमन्त्रयत तस्मै चतुर्थगो होत प्रत्यशृणात् स चतुर्होतो भवत् चतुर्होतो हवैन मैषः तं वा एतं चतुर्होतगं सन्तम् चतुर्होते त्याजक्षते परोक्षेण परोक्षप्रिया इव हि देवाः तमब्रवीत् त्वं वै मे निष्ठगो होत प्रत्यश्रौषि त्वयै नानाख्यातर इति तस्मान्नुहै नागुश्चतुर्होतार इत्याजक्षते तस्माच्छुश्रोषः पुत्र नागुं हृद्यतमः निदिष्ठो हृद्यतमः निदिष्ठो ब्रह्मणो भवति य एवं वेद विष्णार्विष्णार्नुकम् गन्न विष्णार्विष्णार्नुकम् नुकम् गन्नुनुकम् वीर्याणि वीर्याणि गन्नुनुकम् वीर्याणि कं वीर्याणि वीर्याणि गङ्गं वीर्याणि प्रप्रवीर्याणि गङ्गं वीर्याणि प्रा वीर्याणि प्रप्रवीर्याणि वीर्याणि प्रवाचं वाचं प्रवीर्याणि वीर्याणि प्रवाचम् प्रवाचं वाचं प्रप्रवाचय्याय वाचं प्रप्रवाचय्यः वाचय्याय वाचं वाचय्यः पार्थिवानि पार्थिवानि यो वाचं वाचय्यः पार्थिवानि यः पार्थिवानि पार्थिवानि यो यः पार्थिवानि विममे विममे पार्थिवानि यो यः पार्थिवानि विममे पार्थिवानि विममे विममे पार्थिवानि पार्थिवानि विममे रजांसि रजांसि विममे पार्थिवानि पार्थिवानि विममे रजांसि विममे रजांसि रजांसि विममे विममे रजांसि विमम इति विममे रजांसि रजांसि यो अस्काभायदस्काभायद् यो यो अस्काभायदुत्तरमुत्तरमस्काभायद् यो यो
अस्कभायदुत्तरम् अस्कभायदुत्तरमुत्तरमस्कभायदस्कभायदुत्तरम् सदस्थम् सदस्थमुत्तरमस्कभायदस्कभायदुत्तरम् सदस्थम् उत्तरम् सदस्थम् सदस्थमुत्तरमुत्तरम् सदस्थम् विचक्रमाणो विचक्रमाणः सदस्थमुत्तरमुत्तरम् सदस्थम् विचक्रमाणः उत्तरमित्युतोत्तरम् सदस्थम् विचक्रमाणो विचक्रमाणः सदस्थम् सदस्थम् विचक्रमाणः त्रेधा त्रेधा विचक्रमाणः सदस्थम् सदस्थम् विचक्रमाणः त्रेधा सदस्थमिति सदस्थम् विचक्रमाणस्त्रेधा त्रेधा विचक्रमाणस्त्रेधोरुगाय पूर्वगाय स्त्रेधा विचक्रमाणो विचक्रमाणस्त्रेधोरुगायः विचक्रमाण इति विचक्रमाणः त्रेधोरुगाय पूर्वगाय स्त्रेधा त्रेधोरुगायः उरुगाय इत्युरुगायः श्रियमेव वृन्दे शीते वाते पुनन्निवेत्याः क्षेमो वैराष्ट्रस्य शीतो वातः क्षेममेव वृन्दे फाल्गुणे मासि पूर्णायाम् उत्तरक्षेन्दुवासरे गोविन्दराजो भगवान् प्रादुराशीर्महामुने श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् Thank you.
प्रयच्छ प्रयच्छ